वृष्णे शर्धाय सुमखाय वेधसे नोधस्सुवृत्तिं प्रभरामरुद्भ्या अपो न धीरो मनसा सुहस्त्यो गिरः समञ्जे विदथे श्वा भुवा तेजज्ञिरे दिव ऋष्वास उक्षणो रुद्रस्य मर्या असुराः अरेपसा पावकाः शुचयः सूर्या इव सत्त्वानो न द्रप्सिनो घोरवर्पसाः युवानो रुद्राः अजरा अभोघनो वक्षुरध्रिगा वा पर्वताः इवाः दृढाचिद्विश्वा भुवनानि पार्थिवा प्रच्यावयन्ति दिव्यानि मज्मनाः चित्रैरञ्जिभिर्वपुषे व्यञ्जते वक्षः सुरुक्मः अधियेतिरे शुभेः अंसेष्वेषान्निमिमृक्षुरृष्टयः सा कञ्जज्ञिरेः स्वधया दिवो नरा ईशानकृतोऽधुनयोरिशादसो वातान्विद्युतस्तविषीभिरक्रताः दुहन्त्यूधर्दिव्यानि धूतयो भूमिं पिन्वन्ति पयसा परिग्रयाः पिन्वन्त्यपो मरुतः सुदानवा पयो घृतवद्विदथेष्वा भुवा अत्यन्नमिहे विनयन्ति वाजिनमुत्सन्दुहन्ति स्तनयन्तमक्षितम् महिषासो मायिनश्चित्रभानवो गिरयो नस्वतवसो रघुष्यदा मृगाः इव हस्तिनः खादथा वनाय दारुणेषु तविषीरयुग्ध्वम् सिंहाः इव नानदति प्रचेतसः पिशाः इव सुपिशो विश्ववेदसाः क्षपो जिन्वन्ता पृषतीभिरृष्टिभिः समिल् सबाधशवसा हि मन्यवाः रोदसी आवदता गणश्रियो नृषा च शूराशवसा हि मन्यवाः आवन्धुरेष्वमतिर्नदरिशता विद्युन्नतस्थौ मरुतो रथेषु वाः विश्ववेदसो रयिभिः समोकसः सम्मिश्लासस्तविषीभिर्विरप्सिना अस्तार इषुन्दधिरे गभस्त्योरनन्दशुष्मा वृषखादयो नरा हिरण्ययेभिः पविभिः पयो वृध उज्जिघ्नन्द आपथ्यो न पर्वतान् मखाः अयासस्वसृतो ध्रुवच्युतो दुध्रकृतो मरुतो भ्राजदृष्टयाः घृषुं पावकं वनिनं विचर्षणिं रुद्रस्य सूनुं हवसा गृणीमसी रजस्तुरन्तवसं मारुतङ्गणमृजीषिणं मृषणं सश्चतश्रियेः प्रणु समर्थशवसायन अतितस्थौ व ऊतीमरुतोऽयमावतः अर्बद्भिर्वाजं भरते धना नृभिरापृच्छ्यं क्रतुमाः क्षेति पुष्यति चर्कृत्यं मरुतः सुदुष्टरन्द्युमन्दं शुष्मं मघवत्सुधत्तनाः धनस्पृतमुख्यं विश्वचर्षणिन्तोकं पुष्येम तनयं शतं हिमाः नूष्ठिरं मरुतो वीरवन्दमृतीशाहं रयिमस्मासु धत्ताः
सहस्रिनं शतिनं शूशुवां सम्प्रातर्मक्षुधिया वसुर्यगम्याल्